वदत संस्कृतं, पठत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैकं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तः वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। गतवर्गे वयम् उपसर्गः इति पठितवन्तः। 22 उपसर्गाः सन्ति, 22 उपसर्गाः सन्ति इति वयं दृष्टवन्तः। प्र, पर, अप, सम, अनु, अव, निस्, निर, दुस्, दुर्, वि, आङ्, नि, अधि, अति, अपि, सु, उत्, अभि, प्रति, परि, उप इति 22 उपसर्गाः सन्ति। उपसर्गाः धातोः पूर्वं भवन्ति। उपसर्गयोजनेन कदाचित् धातोः पुष्टिः भवति। उपसर्गयोजनेन कदाचित् धातोः अर्थः परिवर्तितः भवति, अथवा कदाचित् विरोध अर्थः, ऑपोजिट मीनिंग, विरोध अर्थः अपि भवति। कदाचित् द्वित्राः उपसर्गाः अपि धातुना सह युक्ताः भवन्ति। द्वित्राः, 2 or 3 or 2 or more। उपसर्ग कारणेन कदाचित् समटाइम, नॉट ऑलवेज, कदाचित् परस्मैपदी धातुः आत्मनेपदी रूपम्, आत्मनेपदी धातुः परस्मैपदी रूपं च प्राप्नोति। लङ्कारणे, लङ्लकारकरणे आ इति वयं धातोः उपसर्गात् अनन्तरं धातोः पूर्वं योजयामः। अलम, बहिस्, अनंत, अंतर, previously it was typed as alas. I have noticed later only it should be alam, not alas. Alam. If you have took the printout, please correct it as alam. Alam, bahis, antar इत्यादयः, स्वी, उष्णी, सज्जी इत्यादयः उपसर्गतुल्याः भवन्ति। उपसर्गस्य पृथक् अर्थः न भवति। यदा उपसर्गः धातुना सह वयं योजयामः तदा एव तत्र स्पष्टः अर्थः भवति। उपसर्गस्य विषये वयम् इतोपि किञ्चित् वयं पठामः। मैथिली राघवन भगिनी, आं महोदय, कृपया पठतु। दृश्यते वा? स्क्रीन् दृश्यते वा? पठितुं शक्नोति वा? भवत् देवः नमति। देवः नमति वा? भक्तः भक्तः देवं नमति। भक्तः देवं नमति। भक्तः देवं प्रणमति। भक्तः देवं नमति,
भक्तः देवं प्रणमति। प्रणमति। पठतु। बालः अजः अजाम् अजां कर्षति। कर्षति हाँ, अजां कर्षति। बालः अजाम् आकर्षति। आकर्षति कर्षति आकर्षति। आकर्षति। अत्र पश्यन्तु प्रथमे वाक्ये नमति प्रणमति अर्थभेदः भवति वा? अर्थभेदः भवति वा? मीनिंग सेम सेम मीनिंग, अर्थभेदः नास्ति। नमति प्रणमति। अत्र उपसर्गः कः अस्ति? कर्षति आकर्षति। प्रथमवाक्ये प्रथमे वाक्ये प्रणमति प्र उपसर्गः प्र। प्र द्वितीये वाक्ये कर्षति आकर्षति अर्थभेदः भवति वा? नास्ति नास्ति महोदय। समान अर्थः। अत्र उपसर्गः कः? उपसर्गः। मनीषा भगिनी आं महोदय। कृपया पठतु। आं महोदय। छात्रः गुरुं परिपृच्छति। अत्र स्क्रीन् दृश्यते वा न वा? दिस्ति महोदय। दृश्यति महोदय। हाँ। छात्रः गुरुं परिपृच्छति। परिपृच्छति सेकेंड सेंटेंस, फर्स्ट सेंटेंस। आम् आं महोदय। छात्रः गुरुं पृच्छति। पृच्छति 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 मीन्स छात्र गुरु को पूछ रहे हैं। पूछ रहा है। छात्रः गुरुं परिपृच्छति। परिपृच्छति मीनिंग पृच्छति परिपृच्छति। अत्र कः उपसर्गः? परि। परि इति उपसर्गः अस्ति। परिपृच्छति। अर्थभेदः अस्ति वा? नास्ति महोदय। नास्ति। धन्यवादः भगिनी। धन्यवादः महोदय। विद्या भगिनी। श्रीविद्या भगिनी अस्ति वा? विभव। आं महोदय। एकं वाक्यं पठतु। हाँ महोदय। कृष्णः वस्त्रं हरति। राजा शत्रून् संहरति। हरति संहरति। अत्र कः उपसर्गः अस्ति? सम् इति उपसर्गः अस्ति। हरति संहरति। अर्थभेदः अस्ति वा? अस्ति। अर्थभेदः नास्ति। हरति संहरति इति अर्थः किलिंग। हरति इति अर्थः स्टीलिंग। अर्थभेदः अस्ति। धन्यवादः। धन्यवादः सर। वेंकटरामन महोदय। हाँ महोदय। एकं वाक्यं पठतु। बालिका जलं नयति। बालिका जलं आनयति। नयति आनयति। There is no need to translate each and every word and or sentence. You can, by seeing picture itself, you can understand it. नयति आनयति अर्थभेदः अस्ति वा? अस्ति। अस्ति। नास्ति नास्ति। नास्ति वा? अस्ति सर। अस्ति अस्ति महोदय। आम् आम्। अर्थभेदः अस्ति। भिन्नः अर्थः भवति। विरोधार्थः भवति। नयति टेकिंग, आनयति ब्रिंगिंग। विरोधार्थः भवति। अत्र कः उपसर्गः? आ इति उपसर्गः। कः कः उपसर्गः? अस्तु महोदय, धन्यवादः। धन्यवादः। वनजा भगिनी। वनजा भगिनी।
प्रकाश महोदय, प्रकाश महोदय, उषा नंदिनी भगिनी हाँ महोदय। आगच्छतु। हाँ, वाक्यं पठतु। Screen just Screen is there. I can't do yeah. anything for the screen. Okay. Balaka. बालकः। Okay, second one. Balakah. Vidalam. Vidyalaya gachati. Balakah Vidyalayam gachati. Balakah graham pratyagachati. Gachati प्रत्यागच्छति। अत्र कः उपसर्गः? प्रत्या इति उपसर्गः अस्ति वा? विरोधार्थः। कः उपसर्गः इति प्रथमः प्रश्नः। प्रति इति उपसर्गः। अनन्तरम् आ इति उपसर्गः अस्ति। उपसर्गद्वयमस्ति अत्र। प्रति आ। ओके। उपसर्गद्वयमस्ति। अत्र अर्थभेदः भवति वा? नास्ति महोदय। नास्ति। Gachati is coming. Going. Gachati is going. Gachati is going. Coming. That opposite coming. Returning. Coming back, returning. Yeah, returning, coming. अर्थभेदः अस्ति वा नास्ति वा? अस्ति। अस्ति, विरोधार्थः भवति। अस्तु, धन्यवादः भगिनी। Thank you. उषा अय्यर भगिनी। त्रिपुरा सुंदरी भगिनी। त्रिपुरा सुंदरी भगिनी। ओवरा। प्रावृत्सु rainy season. प्रावृत्सु वृष्टिः। प्रावृत्सु वृष्टिः भवति। In rainy seasons it rains. प्रभवति। अत्र अस्ति किमस्ति वाक्यम्? प्रावृत्सु शृणोतु भगिनी, तिष्ठतु, शृणोतु भगिनी। कीप लिसनिंग। तारेन्द्र। महोदय। कृपया वाक्यं पठतु। प्रावृत्सु वृष्टिः भवति। हिमालयात् गंगा प्रभवति। भवति प्रभवति। What is उपसर्ग here? प्रा उपसर्गः। भवति प्रभवति। In this sentence, these two sentences, अर्थभेदः अस्ति वा? अस्ति महोदय। अस्ति। भवति means अस्ति इति अर्थः। वृष्टिः भवति, happens. Happening. हिमालयात् गंगा प्रभवति। What is प्रभवति? Starts or occurs. Starts or occurs, happens in a different way. प्रभवति, starts इति अर्थः। धन्यवादाः। धन्यवादः महोदय। बालकः
शिक्षकं पृच्छ पृच्छ इति धातुः पृच्छ धातुः क्रियापदस्य रूपं किम् पृच्छति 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 इति रूपं भवति पृच्छ इति धातु क्रियापदस्य मूलरूपं धातुः पृच्छ धातुः पृच्छति परि उपसर्गः अस्ति परि प्लस पृच्छति परिपृच्छति इदानीं सावधानेन वयं पठामः चेत् धातोः विषये ज्ञातुं शक्नुमः हियर within the bracket he has given the dhatus, so you can study dhatu also here, you can observe the dhatus also. Astu va, listen carefully, don't make noise, I don't want any music anything, without that I am very happy. Sir, have you shared this file in the WhatsApp? Not, because the file size is bigger, that is why it is in printable folder, printable notes folder in the drive. Ravi Babu Mahodaya. Ravi Babu Mahodaya. Shanta. Mahodaya. Namaste Mahodaya. Savadhanena patatu. Mahodaya. Sajjanaha. Janan. Sajjanaha janan. Atra kim asti? उपसर्ग अस्ति उपसर्ग उप अस्ति अनन्तरं धातुः कः धातुः करोति कृ धातुः करोति कृ करोति इति क्रियापदम् इदानीम् उपसर्गसहितं वदतु करोति उप प्लस करोति उपकरोति तावदेव उपकरोति महोदय पृच्छ पृच्छति परिपृच्छति परिपृच्छति कृ करोति उपकरोति उपकरोति महोदय अग्रे पठतु जनकः पुत्रं धातु इति है महोदय तत्र धातुः अस्ति हुया इति हुया इत्युक्ते हुया इति धातुः ह्वयति इति अस्ति ह्वयति महोदय अत्र धातुः किम् उपसर्गः कः अस्ति पश्यतु आह्वयति we have seen आह्वयति पिता पुत्रम् आह्वयति आह्वयति महोदय आह्वयति धन्यवादः महोदय कृपणः इति मैसर् कृपणः धनं गृह क्रियापदम् संग्रह फर्स्ट क्रियापदम् let us see and then we add उपसर्गः गृह गृह्णाति संगृह्णाति कृपणः धनं संगृह्णाति कुमारः विदेशात् गच्छति निर्गच्छति बालः उद्याने हरति विहरति नास्ति you are telling entirely different विहरति छात्रः परीक्षायाम् अधिकान् अंकान् प्राप्नोति गेटिंग सर्पः
वल्मीकात् निस् सृ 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 धातुः सरति सरति मूव मूविंग सर्पः वल्मीकात् निस् परस्य सरति निस्सरति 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 शरीरात् स्वेदः भू भवति प्रभवति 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 you have to remember these dhatus. गंगा हिमालयात् वहति वहति प्रवहति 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 not प्रभवति वह वहति वहति प्रवहति प्रवहति भक्तः देवं भक्त्या प्रणमति प्रणमति because of ra is there, na becomes na now. प्रणमति प्रणमति महोदय शरीरात् स्वेदः किं? स्वेदः sweating. प्रभवति प्रभवति means जनयति इति अर्थः. भवति इति अर्थः. प्रभवति. ओके प्रभवति. happens occurs. ओके. बालः पुस्तकं स्यूते क्षिप क्षिपति क्षिपति क्षिप क्षिपति निक्षिपति somewhere noise is coming, mic noise is coming. क्षिप क्षिपति अत्र किमस्ति नि प्लस क्षिपति किं भवति निक्षिपति रजकी वस्त्रं क्षाल क्षाल प्रक्षालयति प्रक्षालयति सेवकः भारं नयति उन्नयति उत्त प्लस नयति तत्र because of santi it becomes उन्नयति उन्नयति उत्त प्लस नयति उन्नयति उत्त प्लस नयति उन्नयति because of sandhi. Somebody is making sound there. It means what? To pick up. उन्नयति lifting. उत्नयति उन्नयति lifting. सेवकः भारं उन्नयति. देवः भक्तं गृह्णाति अनुगृह्णाति अनुगृह्णाति means blessing blesses. देवः भक्तं अनुगृह्णाति. छात्रः शिक्षकं पृच्छति परिपृच्छति. शिष्यः between paripृच्छति and पृच्छति. No meaning difference. Paripृच्छति same. What is पृच्छति? Asking. Paripृच्छति also asking only. No meaning difference. It's not like again asking again. It's not like that. No, प्रतिपृच्छति नास्ति. परिपृच्छति. Asking only. शिष्यः पाठं वदति अनुवदति. It is not lang lat gila. You are not adding a there. So anuvadati. Okay. If you are making lang lakara, then anuvadat. Anuvadati.
विष्णुः क्षीरसागरम् अनुवसति अधिवसति अधिवसति. At one mic here, heavy noise is coming. That mic should be closed. अत्र पश्यतु. वरुणः पर्वतं रुह् इति धातु. रुह् इत्युक्ते रोहति. आरोहति. आरोहति. सेवकः द्वारं दधाति. अपि ददाति. दधाति. अपि दधाति. अपि ददाति. अपि ददाति क्लोजिंग. ददाति गिविंग और ओपनिंग. गिविंग और ओपनिंग. दधाति. Api dadati closing. So it becomes entirely different meaning. Vyadaha dhanyam kru. It is not kru. Kru. Dirghaha. Vikrinati. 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 Vikrinate. Vikrinati अथवा vikrinite. द्वयमपि अस्ति. वयपति. Krinati. Please understand, there is heavy music noise coming, outside noise coming. It makes different disturbance to others. महोदय व्याधः इत्युक्ते कृषिकः नास्ति. व्याधः is the hunter. Hunter. Dhanayam means Dhanyam. What is dhanyam? Grains. Grains. Could you write the krinoti? Krinita. Vikrinite is also correct now. उभयपदी धातु. कृ धातु. कृ नास्ति. कृ. क्रीणाति. विशेष क्रियापद समये वयं पठितवन्तः. क्रीणाति. ओके. क्रीणाति. अथवा आत्मनेपदी मध्ये क्रीणीते इति भवति. उभयपदी धातुः. क्रीणीते. विक्रीणाति अथवा विक्रीणीते. द्वयमपि शुद्धम्. Mahodaya, Vyadaha means hunter or farmer? Vyadaha hunter. Hunter only, okay. He gets dhanyam from forest and he sells it. Dhanyavadam. Understood. Just once again, let us study about the kriya dhatu. Prich, prichati. Karoti. Kya, payati. Payati. Grih, grinhati. Grinhati. Kam, gacchati. Kru, harati. Aap, apnoti. Tru, sarati. Tru, sarati. Srij, srijati. Tru, sarati. Trijj iti अन्यं धातुम् अन्यः धातुः अस्ति. तृज्. तृज् सृजति. This is which page, Mahodaya? That is not in the group. That is there in the drive only. महोदय सर्पः तल्मीखात् निःसृजति इत्युक्ते किं महोदय? निस्सरति. Coming out. सृजति किल? सृज् नास्ति. सृज् नास्ति. सृ. सरति.
Sarati. अर्थं किं महोदय? दल्मीकात् वल्मीका इत्युक्ते वाल्मीकि अस्ति किल? वाल्मीकि कुतः आगच्छति? वल्मीकात् आगच्छति, वल्मीकः. अस्तु अस्तु महोदय, What we say in English for Valmika? Anthill. सर्पः कुतः भवति आगच्छति? सर्पः कुतः? From where? Valmikaat. Nissarati means moving. It is goes away. Nissarati. Sarati means moving away. Go, speed, run away. Just it is flow iti artha. It goes out. Astu? अस्तु महोदय, धन्यवादः. भू धातुः अस्ति. भू भवति, वह वहति, नम नमति, क्षिप क्षिपति, क्षाल क्षालयति, क्षालति नास्ति, क्षालयति, नी नयति, गृह गृह्णाति, पृच्छ पृच्छति, वद वदति, वस वसति, रुह रोहति, वरुणः पर्वतम् आरोहति, दधाति, अपि दधाति means closing. क्रीणाति, विक्रीणाति. अस्तु वा? कोऽपि एकवारम् एतस्य रूपाणि वदतु. कः वदति? ओन्ली क्रियापदस्य उपसर्गसहित क्रियापदस्य. भगिनी अनन्तरं सः कृष्णमूर्ति आगच्छति, अनन्तरं भगिनी आगच्छतु. कृष्णमूर्ति. पृच्छति. आं महोदय. पृच्छति, परिपृच्छति, करोति, उपकरोति, ह्यति, आह्वयति, आह्वयति, गृह्णाति, संगृह्णाति, गच्छति, निर्गच्छति, हरति, विहरति. संगृह्णाति. 1 minute भगिनी आगच्छामि. मूर्ति, धन्यवादः कृष्णमूर्ति महोदय. धन्यवादः महोदय. गृह्णाति, हाउ वी राइटिंग गृह्णाति? अत्र एव न लिखामः. गृह्णाति. Now we are adding some here. So it becomes sangrihnati, but you have to be careful. Mu asti kila. It is not the end of the word. Correct. It comes in between the word now. So what we have to see? What is the next letter? It is vargiya vyanjanam. So we have to put 5th letter of that varga. What is that? Sang. Oh, sang. Okay. Sangrihnati. Nati. Okay. Sangrihnati. Spashtam va? Spashtam. If it is in between the word, in between a word,
If after that any Vargiya Vyanjanam comes, fifth letter will come. Otherwise, Yeah. Anuswara will come. If it is not a Anuswara. Vargiya Vyanjanam, Anuswara will Hmm. come. Samskritam. Samskritam. Atra pashyatu. Samskritam. How you are writing Samskritam? With the Ah. dot. Here, how we are ऊपर putting अनुस्वारः Anuswara. Because the next letter, Sa, is not Vargiya Vyanjanam. Vargiya Vyanjanam. Okay. Spashtam va? Spashtam. इदानीं कः पठति? भगिनी पठतु. Sir, that 1 second that how to pronounce this? Hyadi. Hyadi. आह्वयति वा? Ahvayati. तत्र धातुः अस्ति ह्वै. ह्वै. क्रियापदं भवति ह्वयति. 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 उपसर्ग. What is उपसर्ग? ह्वयति. Upasarga there. So what will become? Ahvayati. Ahvayati. Meaning ahvayati. Invite, call. Ahvayati. Pita putram ahvayati. Grihastha atitim ahvayati. Ahvana patram isti asti kila. Ahvanam. Mama grihe puja asti. Mama putrasya vivaha asti. Ahvayati. Ahvayati. Invite. Ahvayati. Ahvayati. Bhagini patatu. अहं वा महोदय मीनाक्षी पठतु भगिनि. वि प्लस हृ हरति विहरति प्र प्लस आप्नोति प्राप्नोति. मन्दं पठतु भगिनि सावधानेन. निस् प्लस सृ निस्सरति. सृ सरति निस्सरति. एवं पठामः. आप आपनोति प्राप्नोति. भू प्लस भू भवति भू भवति भू भवति प्रभवति. प्रभवति. वह वहति प्रवहति. वह वहति प्रवहति. नम नमति प्रणमति. प्रणमति. अस्तु. क्षिप क्षिपति निक्षिपति. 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 अस्तु. निक्षिपति. चालयति प्रक्षालयति. प्रक्षालयति. नयति उत् प्लस नि उन्नयति. उन्नयति. Because of sandhi it becomes ta becomes na. उन्नयति. उन्नयति. गृह्णाति. अनु प्लस गृह्णाति becomes अनुगृह्णाति. अनुगृह्णाति. उत्तमं. धन्यवादः भगिनी. धन्यवादः. प्रेमा भगिनी. आं महोदय. आगच्छतु. कृपया पठतु. पृच्छ. पृच्छति. परिपृच्छति. अनु प्लस वदति अनुवदति. उच्चैः वदतु स्पष्टतया. किम् अभवत्? सैलेण्ट्. MG भगिनी. ओवर. पठतु महोदय. Mother, can I? You can't, I think. No, just Sir, try. Prema is there. Which Prema? Prema number 2 now. महोदय. आगच्छतु. पृच्छति परिपृच्छति. वदति अनुवदति. वसति अधिवसति. रुह रोहति. रोहति आरोहति. आरोहति. अपि ददाति.
दधाति ददाति दधाति अपि ददाति धा धातुः अस्ति दधाति इति रूपम् कृ एकनिमिषम् आगच्छामि धा धातुः क्रियापदस्य रूपं दधाति दधाति किं भवति अपि इति उपसर्गः अपि ददाति अपि दधाति अपि दधाति अस्तु धन्यवादः इतोपि एकमस्ति धन्यवादः Dadati means to open and Open. api dadati means to close. आम् आम् Okay. कृ कृ इति अस्ति कृ कृ करोति कृ करोति कृ क्रीणाति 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 विक्रीणाति धन्यवादाः सर्वेभ्यः म्यूट् कुर्वन्तु म्यूट् कुर्वन्तु मैथिल्या आं महोदय अत्र पश्यतु अगच्छत् अनयत् अहरत् आरोहत् एतानि कानि व्हाट इज दीस् फॉर्म्स लट् लकारः वा लङ् लकारः वा लङ् लकार लकार महोदय लट्टा लङ् महोदय लङ् लङ् लकारः उपसर्गः नास्ति गच्छति अगच्छत् नयति अनयत् हरति अहरत् आरोहति आरोहत् अरोहति क्षम्यतां रोहति अरोहत् रोहति अरोहत् now we have to add a upasargah where along with the lang lakara we are adding a upasarga Maitiliya patatu आगच्छत् आनयत् आहरत् आरोहत् एकनिमिषं तिष्ठतु आ प्लस गच्छति आगच्छति आगच्छति आगच्छत् आ प्लस नयति आनयति आनयत् आ प्लस हरति हरति आहरति आहरति आहरत् आ प्लस रोहति आरोहति आरोहत् स्पष्टं वा स्पष्टं महोदय अग्रे पठतु अपतत् अपतत् उत्पतत् उत्पतत् पश्यतु little confusion is there for you here the word is given lang lakara first you imagine the lat lakara then add upasarga then make it lang lakara astu va for example please mute it for example see here it is mentioned lang lakara what I want गच्छति नयति हरति रोहति आगच्छति आनयति आहरति आरोहति now we have to make lang lakara spashtam va what is given lang upasarga plus lang has given you try lat plus upasarga plus lat अपतत् लट्टा लंगा लट् लट् लकार लंग लकार अपतत् लंग लकारः लट् लकारे पतति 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 उत् प्लस पतति उत् प्लस पतति उत्पतति उत्पतति अस्य लंग लकारः कः उत्पतत् लंग लंग उदपतत् उदपतत्
पतत् अपतत् अपतत् पतति पतति उत्तुपसर्गः किं भवति उत्तुपसर्गः पतति किं भवति उत्पतति उत्पतति कपिः उत्पतति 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 लट् वा लङ् वा लट् उत्पतति लट् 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 लकारः पतति पतति अस्य लङ् लकारः कः पतति अपतत् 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 इदानीम् उत्तुपसर्गः अस्ति उत् प्लस् अपतत् किं भवति इति प्रश्नः उत् प्लस् अपतत् किं भवति उदपतत् तत्र सन्धि भवति सन्धि भूत्वा तकारः गच्छति तत्र दकारः आगच्छति उदपतत् उद् द प्लस् उदपतत् उत्पतत् उदपतत् उदपतत् इति भवति स्पष्टं वा स्पष्टं महोदय उत् अपतत् उदपतत् उत् अगच्छत् उदगच्छत् उदगच्छत् उत् अतिष्ठत् उत्तिष्ठत उत्तिष्ठत् उत्तिष्ठत् उदतिष्ठत् उत्तिष्ठति उत् उदतिष्ठत् उदतिष्ठत् लङ्लकारे उदतिष्ठत् धन्यवादः भगिनी धन्यवादः ता only किं महोदय it plus ta only how it becomes da because it is just sandhi महोदय तत्र okay ma'am it becomes there just sandhi oh we have not studied any sandhis here so many sandhis are there What is that? udapatat Udgachat. Ugachat. उदगच्छत् उत् अगच्छत् किल उद् अगच्छत् किं भवति Udagachat. उदगच्छत् उदगच्छत् अस्तु वा धन्यवादः धन्यवादः महोदय अस्तु स्पष्टं किल इदानीं कः पठति कोऽपि एकः आगच्छतु सर आई विल रीड वदतु श्रीकला श्रीकला भगिनी आगच्छतु मन्दं पठतु महोदय श्रीनिवासः श्रीनिवासन् अनन्तरम् आगच्छतु इदानीं श्रीकला भगिनी महोदय पश्यतु उपसर्गः अस्ति अनु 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 उपसर्गः अगच्छत् इति लङ् लकारः इदानीम् अगच्छत् अनु प्लस् अगच्छत् अन्वगच्छत् अन्वगच्छत् just give me 1 minute time here अनु इति उपसर्गः गच्छति इति क्रियापदं गच्छति किं भवति अनुगच्छति अनुगच्छति अनुगायति अनुगायति अनुवदति अनुवदति अनुगच्छति इति लट् लकारः इदानीम् अनुगच्छति इत्यस्य लङ् लकारः आवश्यकः गच्छति लङ् लकारः अगच्छत् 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 that is what given in the given here अस्तु वा in this case any doubt why it is akarot ahot because this is all given lang lakarah now we are adding upasarga sahita so what correction will be there anu upasargah asti anu anu plus agacchate tatra u asti kila u kim bhavati u bhavati
वु किं भवति वु किं भवति वु भवति वु भवति अतः किं भवति आ अन्वगच्छत् अन् वु आ अन् वु आ अन्वा अन्व अन्वगच्छत् अन्वगच्छत् अनुगच्छत् अनुगच्छति अन्वगच्छत् अन्वगच्छत् स्पष्टम् अनु अगच्छत् अन्वगच्छत् अन्वगच्छत् अनु असरत् अन्वसरत् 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 अनु अकरोत् अन्वकरोत् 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 अनु प्लस अधावत् अन्वधावत् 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 Here anu is upasarga. Gacchati, sarati, karoti, dhavati iti kriyapadam. Tasya langlakaraha agacchate, asarate, akarot, adhavat. Yada upasarga sahita bhavati langlakaraha anvagacchate, anvasarate, anvakarote, anvakarote, adhavate. अन्वधावत् Astu spashtam? स्पष्टम् इदानीं कः Four times, sir. किं भगिनि? The meaning changes. Can you repeat one more time? Which one begini? Pashatu. First you have to see this one. Kriyapadam. Gacchati, sarati, karoti, dhavati. Spashtam va? Gacchati, sarati, karoti, dhavati. Spashtam va? Spashtam. तर्हि तस्य लङ्लकारः कः? गच्छति अगच्छते, सरति असरत्, करोति अकरोत्, धावति अधावत्. Now you remember now what is that? उपसर्ग. उपसर्ग सहित धातुः अस्ति. लङ्लकारं कुर्मः. अनु प्लस अगच्छते अन्वगच्छते, अनु प्लस असरते अन्वसरते, अनु प्लस अकरोते अन्वकरोते, अनु प्लस अधावते अन्वधावते. स्पष्टं वा? That means from lung, which trans we imagine the let form. Again we change it to along with upasarga. We add the let form. We get the lung. No. You are saying I am just making for our knowledge purpose only. Agachat. Okay. What is agachat? Agachat is the lung of gacchati. Gacchati. Now you think there is a upasarga anu. So anu. What will be the anu plus agachat? Anvagachat. So anvagachat. Understood. Evameva. Asarat means asarat is the lung of sarati. Sarati. Now we are adding upasarga anu. Anu plus asarat anvasarate. Anvasarate. Karoti akarote. Akarote. Anu plus akarote. Anu plus anvakarote. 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 Dhavati adhavate. Anu plus adhavate. Anvadhavate. Anvadhavate. अस्तु श्रीनिवासन जी. बहुत धन्यवाद महोदय. pra plus abhishat. Abhishat means vishati abhishate. pra plus vishati pravishati. pra plus abhishate किं भवति? प्राविशते. हरति अहरते. प्रा प्लस अहरते प्राहरते. क्षालयते अक्षालयते प्राक्षालयते. अस्तु वा? अस्तु महोदय. I think in our Lankakara I have deleted
prakshalayati. Why? Because it becomes prakshalayat. Prakshalayat. अस्तु वा? अस्तु महोदय. इदानीं पश्यतु. अलिखत्. What is अलिखत्? लिखति. लङ्. लिखति. लिखति अलिखत्. विलिखति. विलिखति व्यलिखत्. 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 V becomes vya. V becomes vya. Why? Because of sandhi. It means V plus A, sorry. V plus A. V plus A, vya. It becomes vya. Yeah, okay. Sandhi. Vyalikat. अच्छा. V plus aharat. Yaharat. Yaharat. Viharati, vyaharati. Yaharat. Viharati, yaharati. Smarati, asmarati. Vismarati. Vismarati. Vyasmarat. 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 Aharat. श्रीनिवासन जी और आं महोदय. धन्यवादः महोदय. इदानीम् अरुणा भगिनी. डॉक्टर अरुणा भगिनी. Yes sir. Just listen to me first. Okay sir. हरति. हरति अहरत्. परिहरति किं भवति? परि प्लस अहरत्. परियहरत्. री प्लस आ रिया. री प्लस आ रिया इति भवति. परन्तु वी प्लस आ विया. री प्लस या आ रिया. परियहरत्. परि अहरत् परियहरत्. भगिनी पठतु इदानीं. परि प्लस अत्यजत्. अत्यजत्. अरुणा भगिनी पठतु. पर्त्यजत्. पर्यत्यजत्. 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 कथं लिखामः? पर्यत्यजत्. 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 पर्यत्यजतु. आनयतु. पर्यनयतु. पर्यनयत्. पर्यनयत्. कथं लिखामः? पर्या. फर्स्ट यू हैव राइट पर्या. अनन्तरं किम् अस्ति? पर्या. पर्यत्यजत्. पर्यनयत्. पर्यत्यजत्. त्यजत्. अनन्तरं पर्यनयत. पर्यनयत. नयत्. नयत्. पर्यनयत्. पर्यनयत्. अनन्तरं पीडयत्. पर्यपीडयत्. पर्यपीडयत्. कथं लिखामः? पर्यपीडयत्. मीनिंग ऑफ पर्यपीडयत् महोदय? सेम. पीडयति. व्हाट इज पीडयति? दुर्जनः पीडयति. व्हाट इज पीडयति? कॉज ट्रबल. causing trouble. पर्यपीडयते. he caused trouble. Caused trouble. Okay. अस्तु वा अरुणा भगिनी? ओवर. Yes sir. धन्यवादः भगिनी. धन्यवादः सर. डॉक्टर रंजनी भगिनी आगच्छतु. मम संशयः अस्ति, भवती उत्तरं वदतु. पतति अपतत्. नी प्लस पतति निपतति. नी प्लस पतति निपतति. पतति अपतत्. नी अपतत् निपतत्. न्यपतत्. न्यपतत्. नी प्लस आ न्या. परि प्लस आ परिया. वी प्लस या वी प्लस आ व्या. नी प्लस आ न्या. न्यपतत्. क्षिपति निक्षिपतत्. न्यक्षपत्.
न्यक्षिपत् न्यक्षिपत् न्यक्षिपतु नक्षिपत् न्या न्यक्षिपत् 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 स्पष्टं वा? अग्रे पठामः। भगिनी पठतु किमस्ति? अ प्लस अनमत् अवनत् प्लस अनमत् अवान अ प्लस अनमत् अवानमत् अनमत् अवानमत् अवा हियर सवर्ण दीर्घ संधि अवानमत् वा प्लस अ वा अवानमत् अवाकरोतु अवागच्छतु अवाकरोत् अनन्तरं अवागच्छतु अवागच्छते अवागच्छते। धन्यवादाः। कानिचन वाक्यानि सन्ति तत्र, कृपया कोऽपि पठति वा? कः पठति? सौम्या श्रीनिवासन भगिनी अस्तु महोदय। आगच्छतु। महाराजः सैनिकं प्रत्यवदत्। प्रत्यवदत्। वै इट इज प्रत्यवदत्? प्रति उपसर्ग प्लस अवदत् प्रत्यवदत्। योगी सचिवस्य वचनं निराकरोत्। निराकरोति निराकरोत् अकरोत्। निर् निर् निर्करोत्। निर् अकरोत्। निर् प्लस अकरोत् अकरोत्। वृद्धः द्वारं घाटयत्। उदघाटयत् इति अस्ति अत्र। उदघाटयत् उत् प्लस घाटयत् अघाटयत् उत् प्लस अघाटयत्। शृगालः सिंहाय न्यवेदयत्। न्यवेदयत्। न्यवेदयत् किं भवति? इन्वैटिंग। नी प्लस अवेदयत्। नी प्लस अवेदयत्। वयं दृष्टवन्तः किल नी नी प्लस अपतत् न्यपतत् नी प्लस अक्षिपत् न्यक्षिपत्। अत्र नी प्लस अवेदयत् शिष्यः पर्यपालयत्। अत्र किं भवति? परि अपालयत्। परि अपालयत्। उत्तमम् उत्तमं धन्यवादः। नलिनी नायर भगिनी यस महोदय। आगच्छतु। भोजनम् प्रति प्लस वदति प्रतिवदति प्रति प्लस अवदत् प्रत्यवदत् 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 ई प्लस आ या उत् प्लस घाटयति घाटयति उत् प्लस अघाटयत् उद्घाटयत्। अत्र पश्यतु किं भवति? त् दा भवति द प्लस आ दा उदघाटयत्। स्पष्टं वा? धन्यवादः। नलिनी अगरवाल भगिनी अस्ति वा? अस्तु महोदय। आगच्छतु। वयं कानिचन अभ्यासान् कुर्मः। निवेदयति निवेदयति निवेदयति। अत्र किं भवति? ई प्लस आ या ओके। किं भवति? नि प्लस अवेदयत् न्यवेदयत्। स्पष्टं वा? मीनिंग महोदय वेदयति मीनिंग टेल्लिंग निवेदयति
सन्देशं निवेदयति निवेदनं करोति व्हाट इज निवेदनं करोति To offer to God. offering offer tell Informing. inform just to see Requesting, informing. just to see the one model here nivedayati is the kriyapadapadam tatra ni upasargah vedayati nivedayati ni plus vedayati अत्र लङ्लकार कथं भवति नि प्लस अवेदयत् वेदयति अवेदयत् now what it becomes e plus a is there e plus a किं भवति या भवति so न्यवेदयत् निवेदयत् ओके महोदय थैंक यू अस्तु परिपालयति नलिनी भगिनी वदतु Pari plus palayati is equal to paripalayati. Pari plus apalayat is equal to paryapalayat. उत्तमं समीचीनं पर्यपालयत् वयं दृष्टवन्तः किल पर्यपालयत् अत्र अस्ति किल परि प्लस् अपालयत् पर्यपालयत् तत्र किं भवति ई प्लस् आ is equal to ya. पर्यपालयति उत्तमं अत्र पश्यतु परिशीलयति Parishilayati is pari plus shilayati. Now the lang lakara will be pari plus ashilayat. It will be paryashilayat. पर्यशीलयत् पर्यशीलयत् ई प्लस् आ ई प्लस् आ अनन्तरं अधिगच्छति अधिगच्छति अधि प्लस गच्छति अधिगच्छति अद्य गच्छति धन्यवादः कृपया म्यूट् कुर्वन्तु अन्येषामपि कष्टं भवति एकः उच्चैः वदतु कः वदति इदानीं कोऽपि एकः आगच्छतु सौम्या अस्तु भगिनि आगच्छतु प्रविशति इति अस्ति प्रविशति प्र प्लस विशति प्र प्लस विशति प्रविशति प्रविशति प्र प्लस अविशत् प्र प्लस अविशत् प्रविशत् प्राविशत् केन कारणेन आ प्लस आ इज इक्वल टू आ प्राविशत् उत्तमं प्रकाशयति प्रकाश प्र प्लस काशयति प्र प्लस काशयति प्रकाशयति प्र प्लस अकाशयत् प्राकाशयत् अत्र आ प्लस आ उत्तमम् अंगीकरोति अंगीकरोति अंगी प्लस करोति अंगीकरोति अंगी प्लस अकरोत् ई प्लस अ becomes य अंग्यकरोत् एकनिमिषं तिष्ठतु भगिनि तत्र आङ्गी इति अस्ति आङ् आङ् इति अस्ति गा तत्रैव अस्ति करोति किल आङ्गी आङ्गी वा किं भवति तत्र करोति आङ् उपसर्गः अत्र आङ्गी इति उपसर्गः तुल्यवाचकः तुल्य समानम् अतः आङ् आङ् ग्य आङ्ग्यकरोत् स्पष्टं वा तत्र आङ् उपसर्गः अस्ति
आङ्ग्या इति अपसर्ग तुल्यवाचकः समानं. Samanam it means what are the effect there happens? Same effect here also it happens. Angya karot. Dhanyavadah Bhagini. So what is the meaning of this word, sir? Angya karot? Accepted. Angi karoti accept. Angya karot accepted. Thanks, Mother. Kaha idanim patati? Kopi patati va? MS Bhagini. महोदय आगच्छतु. कानिचन वाक्यानि भवती प्रयत्नं करोतु. Which one, sir? अपहरति. अपहरति. Apa plus harati. Apaharati. And it becomes apa plus aharot. Aharat. And a plus a become a. So it becomes aharot. Punah. Apaharot. Aharat. Katham bhavati? Apa plus harati. Apa plus origin. Harati. First harati. Then it becomes aharat. Katham? Harati becomes harat. Aharat. Harati becomes aharat. Aharat. So a plus a. Apa asti kila? A plus a. A plus a becomes a. A bhavatu. Kim bhavati? Aharat. Pa kim karoti tatra? Swaha bhavati va? Apaharat. Then Apaharat. Apa is upasarga. Apa. So we are making aharat. Apa plus aharat. Apaharat. Understood. Apaharat. Anukaroti. Anu plus karoti. Then anu plus akarot. Then u plus a. It becomes. Anukarot becomes. U plus a kim bhavati? U plus a becomes va. U plus a becomes va. Anukaroti becomes Anvakarot. We have seen already that one. Anvakarot. U plus a becomes va. Anvakarot. Yes, sir. Upakaroti. Anukaroti. Upakaroti. Upakarot also becomes upa plus karoti. Upa plus karoti. Same thing. Upa plus akarot. Then a plus a becomes a. A plus a becomes a only. So ultimately apakarot. Upakarote. Upa plus akarote. Upakarote. A plus a. Upakarote. Dhanyavadah Bhagini. Dhanyavadah. Sir, Usha Bhagini Ayyar astu. Agachatu. Uttishtati. U plus ashtati, sir. Ashtati va? Tishtati kim karoti? प्रयत्नं करोतु भगिनी, चिन्ता नास्ति. U plus उत्तु प्लस तिष्ठति. उत्तु प्लस इष्टति. इष्टति नास्ति, तिष्ठति. दिष्टति. उत्तु प्लस दिष्टति. उद्दिष्टति. और दिष्टति लंग लकारे अधिष्ठत्. उददिष्ठत्. Udatiष्ठत्. Ut becomes uda. Ut becomes uda.
because after that a is there. Udatishthat. Udatishthat. Dhanyavadah Bhagini. Uttamam. Now, question is prativadati. Prativadati. Is it aprativadati or pratyavadati? Pratyavadat. Pratyavadat. Who told Pratyavadat. Who told the first answer? Not Usha. Usha Bhagini va? No, sir. Who told the first answer? Pratyavadat. Is Shuddham. Jayalakshmi. Jayalakshmi. Astu. Jayalakshmi Bhagini agachatu. Others keep muted. Prayatnam karotu. Nir plus a plus kr. Kr means karoti. Nir plus a plus akaroti. Nirakaroti. Spashtam va? Spashtam. Then you try others. Prati plus vada. Pratyavadatta. Pratyavadate. Pratyavadate. Uttamam. Pari plus pala. Paripalayata. Pariyapalayata. Pariyapalayata. Pariyapalayate. Pariyapalayate. Pariyapalayata. Pra plus vraja. Pravrajat. No. Vraj, vrajati. Vraj, vrajati. Vrajati means going. Glowing. Vrajati, going. Pra plus vraj. Prajvalati. Prajavati. Katham bhavati? Pravajati. Pravyajati. Pravrajati. Tishtatu, tishtatu. Pravajayat. Pravajati. Pravrajati. Pra plus vrajati. We are not getting the correct answer, sir. Pravajat. Pravajat. Vrajati. Pravajat. Vrajati. Vrajati becomes Avrajat. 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 Pravajat. Pravrajati. Pra plus a. Kim bhavati? Pravrajate. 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 Spashtam va? Spashtam. Agrimam vadam patatu bhagini. Ut plus stha. Stha dhatuh ityukte tishtati. Uttishtati. Udattishtati. Uttishtati. Udattishtati. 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 Dhanyavadah Bhagini. Uttamam. Kerman Mahodaya. Kermanji. Mahoday. Agachatu Mahoday. You are very silent. Admired. Pratya. Thank you. Astu Mahoday. Agachatu. Prati plus a plus gam. Gam ityukte gacchati kila. Gacchati. A plus gacchati, agachati. A plus gacchati, agachati. Prati plus agachati, pratyagachati. Pratyagachati. Now we have to make the lung. The gachati, agachata. Oh, now the point is where we have to add the a. Lang lakara means adding a. Kila. What is the kriya padam? Prati. Gachati. Gachati. Gam. Gam dhatuh kriya padam gachati bhavati. Kila. Gachati. Yeah. Now, what are the upasargas there? Pratyagachati. Prati plus Prati plus a. Two upasargas are there. Pratyagachati. Wait. Prati plus a upasarga is there. We need lung form. To make lung form, what we are doing normally?
Add all. Adding a before Agacchati. Kriyapadam. What is Kriya. Kriyapadam here? Gachati. Gachati is Kriyapadam. So we are making it as Agachati. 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 Agachat. Astu va? Now you add upasargas. Agachati. Prati plus Agachati. plus a plus a किं भवति? a plus a. Tya. आ भवति आगच्छति. स्पष्टं वा? Tya. आगच्छति. नौ अत्र ई अस्ति आ अस्ति. ई प्लस आ किं भवति? Tya. Tya. या भवति किल? Yeah. So ultimately Pratya. प्रत्यागच्छति. स्पष्टं वा? Swastam, sir. Spashtam. See, there are two upasargas are there. We are adding a after the upasarga. Even 1 or 2 or 3 upasarga a will be there. We don't mind. But we are adding a before the dhatu only. Then we have to add 1 or letters there. A plus a automatically a bhavati. E plus a किं भवति? या भवति. अत्र आ अस्ति कारणेन या भवति. प्रत्यागच्छति. प्रत्यागच्छति. स्पष्टं वा? Spashtam. अग्रिमं पदं वाक्यं पठन्तु. Pari. एतत् समाप्तं किल? न. Sixth one. आमां. परि प्लस् भूषा भाषा. It's like brish. Sati. Bhusha. Pari plus bhusha. भूषते. Paripushati. भूषति. Bhushati. लंग लकारे अभूषत. अभूषत. पर्याभूषत. भूषति इत्युक्ते शोभते इति अर्थः. भूषणं. पर्यभूषते. अशोभता इति अर्थः. स्पष्टं? स्पष्टं महोदय. प्र प्लस नम. नमति. अनमत. प्राणमत. प्रा प्लस अनमत. प्र प्लस अनमत प्राणमत. परन्तु तत्र नत्वं भवति किल? प्रा अस्ति किल? प्रणमत. न. प्रणमत. न. नमति किं भवति? अनमत् किल? अनमत्. इदानीं प्रा योजयतु. प्रा प्लस अनमत्. प्रा प्लस आ प्राणमत. तत्र रा अस्ति इति कारणेन तत्र किं भवति? प्राणमत्. अस्तु वा? धन्यवादः महोदय. धन्यवादः महोदय. पवन महोदय. पवन जी महोदय आगच्छतु. एकं स्वीकरोतु. उप प्लस विश्. विश् धातु विश् विशति. विशति. अविशत्. उप प्लस अविशत्. उपाविशत्. विश् विशति इस् देर्. अथवा तिष्ठति इति अर्थः. विशति इत्युक्ते तिष्ठति. इस् देर्. तिष्ठति अर्थः. उपविशति लङ्लकारे किं भवति? उप् प्लस् अविशत्. उप प्लस् अविशत्. उप प्लस् अविशत् किं भवति? उपाविशत्. उपाविशति इति भवति. आ प्लस् आ भवति.
निर् दिश् दिशति पश्यति दिश् नास्ति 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 दृश्य टू डिफरेंट एक निमिषं wait so far we have seen दृश्य धातुः पश्यति अत्र किम् अस्ति धातुः दिश दिश् धातु दिश् इज डिफरेंट दिशति दिशन्तु दिशति दिशति मीन्स सूचयति इत्यर्थः don't make noise please दिशति सूचयति डायरेक्ट्स आदिशति इति अस्ति किल आदेशः पॉइंटिंग टेलिंग सूचयति इत्यर्थः निर्देशयति डायरेक्ट्स निर् प्लस दिश दिशति निर्दिशति निर्दिशयति दिशति अदिशति निरादिशति निर्देशयति दिशति अदिशत् निर् प्लस अदिशत् निर्यादिशत् कथं भवति निर् ऋ एव किल ऋ प्लस दिश अदिशत् निरदिशत् ऋ रा इति नास्ति ऋ एव ऋ प्लस आ किं भवति रा भवति तावदेव निरदिशत् निरदिशत् just like mathematics निरदिशत् directed अस्तु वा आं महोदय इतोपि एकं स्वीकरोतु प्र प्लस हस् हस् हसति प्रहसति लङ्लकारे अहसत् प्राहसत् उत्तमं धन्यवादः महोदय धन्यवादः महोदय अन्य कोऽपि वदति ठाकुर महोदय आगच्छतु प्राहसति मीनिंग महोदय हसति प्रहसति प्राहसत् लाफ्ड प्रभाकर महोदय यस् आम् आगच्छतु एकं स्वीकरोतु प्रयत्नं करोतु सृ अप प्लस श्रु मीन्स धातु श्रु सरति असरति सरति सरति असरत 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 अप प्लस असरत अपसरत अपासरत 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 अनु प्लस धाव धावति अधावत अधावत अनु प्लस अधावत अनुधावत अन्वधावत ऊभवति चेत् वा भवति किल अन्वधावत अन्वधावत् अनु प्लस गम् गम् मीन्स इट इज गच्छति व्हाट सर अन्य जनाः म्यूट् कुर्वन्तु कृपया गम् मीन्स व्हिच वर्ड सर धातु गम् गच्छति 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 अगच्छत् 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 अनु प्लस अगच्छत् अन्वगच्छत् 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 उत्तमं धन्यवादः धन्यवादः शान्ता भगिनी अस्ति वा शान्ता श्रीनिवासन भगिनी अस्ति वा अस्ति सर आगच्छतु स्वागतम् यस सर स्वागतम् थैंक यू गुरुः नाइस् भवति महोदय कृपया नाइस् म्यूट् करोतु तत्र फैन् भवति खलु स्विच ऑफ द फैन
Something noise coming from your side. Guruhu shishya kam gacchati anugacchati anvagacchate. Anu agacchate anvagacchate. Spashtam va? Okay. Prakashaha krishnam prati vade. Just analysis yourself. Anugacchate. Prati plus vade. Yeah. Prati vada. Prati plus vade. Okay. Prakasha Krishnam Prakashah Krishnam Kriyapadam kim pashyati? Prati Vadat. Vadati kriyapadam. Okay. Vadati kim bhavati langlakare? Avatati. Avadat. Avadate. Prati plus avadate. Pratyavadat. Pratyavadat. प्रत्यवदत् सर प्रत्यवदत् प्रत्यवदत् अस्तु वा धन्यवादः भगिनी सुब्रह्मण्यं महोदय सावधानं सावधानं रामः सीतया सह वनं प्र प्लस व्रज जस्ट थिंक योरसेल्फ easy plus व्रज व्रज प्रजति महोदय प्रजति गच्छति इति अर्थः प्रजति गच्छति प्रजति प्र प्लस प्रजति व्रजति अव्रजत प्र प्लस प्राव्रजत प्राव्रजते प्रा दीर्घः प्राव्रजते व्रजति अव्रजते सीताया सह वनं प्राव्रजत प्राव्रजत व्रजते प्राव्रजते उत्तमं धन्यवादः महोदय थैंक यू सौम्या श्रीनिवासन भगिनी ओवर ओवर धन्यवादः सौम्या भगिनी सौम्या नंबर 1 ओवर सुभाषिनी वेंकटेशन भगिनी हाँ महोदय आगच्छतु स्वीकरोतु शिक्षकः कक्ष्यां प्र प्लस आ प्लस विशति अविशत् आ प्लस अविशत् आविशत् प्र प्लस आ प्राविशत् शिक्षकः कक्ष्यां प्राविशत् टीचर entered the classroom pravishati vishati is there pravishati means entering pravishati बालकः आसने उत्प्लस्था stha means तिष्ठति अदृष्टत् उत्प्लस उददृष्टत् उदतिष्ठत् उत् अतिष्ठत् उदतिष्ठत् तिष्ठत् नास्ति तिष्ठति किल तिष्ठति न तिष्ठतु त्रि वा त्रि कुतः आगच्छति Madam, you are telling three. It is not three. Tishtati. Oh, sorry. Ranasti. Uttirstati.
उदतिष्ठत् उदतिष्ठत् धन्यवादः उत्तमम् उदतिष्ठत् अस्तु वा अग्रे कः पठति कोऽपि आगच्छतु अन्ये जनाः पद्मिनी भगिनी महोदय एकनिमिषम् आगच्छ पद्मिनी भगिनी दाक्षायिणी भगिनी वा अनन्तरं आगच्छतु एकं वाक्यं स्वीकरोतु भगिनी किमस्ति अत्र बालकाः भीमः वनात् नगरं प्रति गच्छति आगच्छत् प्रति प्रति अस्ति किल प्रति अस्ति किल इ प्लस् आ प्रत्यागच्छत् महिला देवतां नमतः अनमत प्राणमत् तत्र नकार गत्वा नकारः आगच्छति प्रणमति नमति प्रणमति न भवति प्राणमत् धन्यवादः आगच्छतु तत्र कः भगिनी दाक्षायणी भगिनी आगच्छतु महोदय बालकः वृक्षतः बालकः कन्दुकं पादेन प्लस् कृ भवति हरति हरति किल हरति हरति आ प्लस् हरति आहरति आहरति वा प्रहरत् हरति हर अहरत् प्रहरत् हरति आहरति बालकः कन्दुकं पादेन प्राहरत् उत्तमम् पंडितः संस्कृतेन शुद्धं वि प्लस् आ प्लस् कृ आहरति संस्कृतेन शब्दं व्याहरति व्याहरति लङ्लकारे व्याहरति व्याहरति इति लट्लकारे लङ्लकारे अव्याहरत् वि उपसर्गः किल व्याहरत् तत्र आ अस्ति पश्यतु तत्र आ अस्ति अव्याहरत् सर् आ किं भवति व्याहरत् वि प्लस् आ अस्ति किल द्वयमस्ति तत्र उपसर्गः अनन्तरं हरति किं भवति आहरत् आ प्लस् आ किं भवति आ भवति इ प्लस् आ किं भवति या भवति इदानीं
व अस्ति या हरत्। हरत् अस्तु वा या हरते धन्यवादः भगिनी मीतिल्या वदति वा मीतिल्या भगिनी वदति वा नास्ति जयन्ती भगिनी अनन्तरं तिष्ठतु तिष्ठतु इदानीं जयन्ती भगिनी वदति जयन्ती भगिनी बालः वृक्षतः फलानि अवचि ची इत्युक्ते चिनोति फलानि चिनोति अचिनोत् अवचिनोतु अचिनोत् अवाचिनोत् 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 चिनोति अचिनोत् अचिनोत् बालः फलानि अवाशिनोत् इतोपि एकं वदतु भगिनी बालः वैट् मिनिट् बालः वृक्षतः फलानि अवाचिनोत् कलेक्टेड् चिनोति चिनोति मीन्स् वाट् प्लक्किङ्ग् आर् कलेक्टिङ्ग् सङ्गृह्णाति सङ्ग्रहं करोति वृक्षात् फलानि सङ्गृह्णाति इति अर्थः he collected fruits from tree सैनिकः पर्वतम् आ प्लस् रुह् भगिनी सैनिकः पर्वतम् आ रुह् रोहति आरोहति आरोहत् आरोहत् धन्यवादः भवन्तः किं कुर्वन्तु प्रथम अभ्यासः क्रिया धातुं स्वीकृत्य क्रियापदरूपं वदन्तु प्रथमं तत् पृथक् कार्यं भवतु अनन्तरम् एतत् कार्यं कुर्वन्तु सुलभः भवति तदा you are right come अस्तु महोदय बीजात् अंकुरः बीजात् अंकुरः उत् प्लस् भू भू इत्युक्ते भवति उद्भवति अनन्तरं लङ्लकारे उदभवत् अस्तु वा महोदय अर्थं किं महोदय बीजात् अंकुरं उदभवत् बीजः इत्युक्ते कः अर्थः सीड् अंकुरः अंकुरः इत्युक्ते स्प्रौट् व्हाट् इस् स्प्रौट् बीज इत्युक्ते सीड् अंकुरः इत्युक्ते germination like putting mहोदय germinate generate if you put the seed in the soil what will come out mहोदय germinates that is what it germinates and become a tree or a plant शुद्धम sir Mahodaya, ek doubt. That ruh one, the previous one, I had some doubt. I couldn't understand. Sainikah, Parvatam. Ruh rohati. Rohati. Arohati is it? Arohati.
आरोहति आरोहत् क्लैम्बिंग आरोहत् क्लैम्ब्ड सैनिकः पर्वतम् आरोहत् क्लैम्ब्ड क्लैम्ब्ड बीजात् अंकुरः उद्भवत् उद्भवत् उद्भवति व्हाट इज उद्भवति उत्पत्ति उत्पत्तिः भवति इत्यर्थः उदपतति अस्तु वा उद्भवति भवति व्हाट इज भवति हैपेंस उदभवत् उत् उत् इज इक्वल टू अराइज अराइज व्हाट अराइज अंकुरः व्हाट इज अंकुरः sapling sprout sprout germinate where from बीजात् from bija अस्तु धन्यवादः that महाप्राणाभः isn't it महोदय उद्भवत् भवति किल भवति महाप्राण भवति happens भवति भवति क्रियापदं भवति भवति अभवत् महाप्राणा भवति इत्युक्ते फीमेल भवति that is the दीर्घ भवति दीर्घ भवति चेत् फीमेल दीर्घ नास्तु ह्रस्वः महाप्राण नास्ति ह्रस्व दीर्घ भवति अभवत् अनन्तरम् उत् उदभवत् उदभवत् अस्तु वा स्पष्टं वा स्पष्टं महोदय धन्यवादः इदानीं कः वदति कोऽपि वदति गीता यस् भगिनी आगच्छतु उच्चैः वदतु किञ्चित् सर्वे शृणुमः मूषकः बिलं प्र प्लस विष विशति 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 अविशत् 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 प्रवेश प्राविशति प्राविशत् प्राविशत् विशति विशति अभिशत् प्रा प्लस अभिशत् प्राविशत् प्राविशत् मूषिकः बिलं प्राविशत् प्राविशत् प्रवेशं कृतवान् इति अर्थः प्राविशत् he entered बिलम् अस्तु वा धन्यवादः प्रभावती भगिनी महोदय आगच्छतु अनन्तरं एमजी भगिनी बी रेडी सर बिलं सः सः विषयं ज्ञात्वा उच्चैः अहसत् प्राहसत् हस् हसति अहसत् प्रा प्लस अहसत् प्राहसत् उत्तमं समीचीनम् एमजी भगिनी हाँ जी धन्यवादः श्रीरामः बहूनि वर्षाणि अयोध्यां प्रथमं पाल् व्हाट इज पाल् पालयति अपालयत् अपालयत् परि प्लस अपालयत् पर्यपालयत् पर्यपालयत् परि प्लस ई प्लस आ किल या भवति पर्यपालयत् स्पष्टं वा भगिनी अस्तु धन्यवादः अग्रे आगच्छति रञ्जनी भगिनी ओवर् रैट् सर वा कल्पना भगिनी आगच्छतु कल्पना महोदय वदतु भक्तः
Sam plus Ra- A plus Radhe. A plus Rag. Rag Dhatu Radhati. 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 Arad. Aradat. A plus Aradat. Aradat. Samyaradat. Wait. Radhati. Radhati. Langlakare. Aradat. Aradat nasti. Aradat. A plus Aradat. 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 Idanim Sam plus Aradat. Mu plus A. Mu plus A ki bhavati. Mu plus A ma kila. Samaradhat. Aradhanam karoti ityartha. Radhati ityukte. Samaradhanam karoti. Samaradhanam karoti इति कः अर्थः? सन्तोषं करोति, समाधानं करोति. देवस्य समाराधनं. राघवेन्द्र आराधनम् इति अस्ति किल? किम् आराधनम् इत्युक्ते? प्रार्थना, पूजा, आराधना. अस्तु, धन्यवादः. Sometimes Samaradhana means Bhojanam, Mahodaya. आराधना इत्युक्ते सन्तोषकरणं. भोजनेन सन्तोषकरणम्. अस्तु. आराधते, आराधनम्, आराधना इत्युक्ते किं? सेवा करोति इति अर्थः. सेवां करोति इति अर्थः. इदानीम् इतोपि सन्ति तत् वयम् अग्रिमवर्गे वयं चर्चयामः. अस्तु वा? भवन्तः किं कुर्वन्तु? एतावत् पर्यन्तं पठितान् एकवारं कृपया अभ्यासं कुर्वन्तु. प्रथमकार्यं तत्र क्रियापदम् अस्ति किल? धातुः अस्ति. धातु क्रियापदं लिखन्तु अभ्यासार्थं. न प्रेषयतु. भवताम् अभ्यासः एव मुख्यः इदानीम्. इदानीं पश्यतु तत्र आवरणे गम् गच्छति, वद् वदति, व्रज व्रजति, विश् विशति एवं लिखन्तु. अनन्तरम् एतस्य उत्तरं लिखन्तु पृथक् द्वितीयस्तरे. अस्तु वा? अभ्यासम् एवं कुर्वन्तु, न प्रेषयन्तु. कृपया भवन्तः लिखित्वा टिप्पणीपुस्तके लिखित्वा अभ्यासं कुर्वन्तु. अभ्यासः एव मुख्यः इदानीं. शब्दज्ञानम् आवश्यकम्. अतः एतस्य अभ्यासः अस्माभिः करणीयः. एकः विषयः अस्ति, गतवर्गे अहम् उक्तवान् वा न वा इति न जानामि, पुनः वदामि. अनेके जनाः पृच्छन्ति, इदानीं वयं बहून् विषयान् पठितवन्तः. तत्र अक्षरं पठितवन्तः, शब्दलेखनाभ्यासं कृतवन्तः, वर्णविस्तारम् अभ्यासं कृतवन्तः. अनन्तरं पदपरिचयं, पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गः, क्रियापदम्, एकवचनं, द्विवचनं, बहुवचनं, प्रथमपुरुषः, उत्तमपुरुषः, मध्यमपुरुषः. अनन्तरं लट्लकारः, लङ्लकारः, संख्यावाचकपदानि, संख्याः, समयः, षड्वादनं, पञ्चवादनं. अनन्तरं लट्लकारः, लङ्लकारः, कथा इति अनेकान् विषयान् इदानीं वयं पठितवन्तः. अतः बहवः जनाः पृच्छन्ति एकां परीक्षां कुर्वन्तु इति. अतः एकां परीक्षां चालयामः. शुक्रवासरे चालयामः वा? 5 minutes. क्वार्टर्लि एक्सामिनेशन्. अस्माकं क्वार्टर्लि एक्सामिनेशन् अङ्कः भवति 120 मार्क्स्. सर्वे जनाः 100 मार्क्स् न, वयं 120 मार्क्स् प्रश्नपत्रं कुर्मः. अस्तु वा? When is the exam? Next week, sir. Friday. After the class exam. Class will be there as it is. After the class exam, question paper will be submitted. Then you have to keep writing. Astu va? You keep, everything online only. Don't worry. You just get prepared for the examination. The question paper will be of 120 marks. All the subject will come there. Astu va? The question paper is under printing now. Not yet ready.
and marks will be announced out of 120, and progress report also will be prepared and will be sent to your spouse. Astu, so be careful. Because next month, Don't publish it, please. no. We will be sending directly to their homes only. Astu. How long is the exam, Mahodaya? 2 hours. 2 hours. My God. Mahodaya. Comfortably you can write it. Astu, because you have learned everything. Class only, no? Otherwise, Saturday, okay? Saturday. Saturday. Yes, Saturday. Okay, sir. Astu, Saturday. Saturday, okay. Okay, what time, sir? Coming Sunday, va? This Saturday. What timing, sir? Kata samaya. Samayah anantram suchayami. You get prepared. I will give the time. 2 hours time I will give. Same 3 to 5, okay. Time I will give your choice. Yeah. 3 to 5 is okay, sir. Whatever you take your time. Is okay, sir. Same time we'll have, sir. 3 to 5. 3 to 5 is okay, sir. Astu, no problem. Okay, sir. I will tell you how I will explain later. So get prepared for the examination. Quarterly examination. Okay. Till today's portion. Today's portion will not be there. Okay. Till Katha only. Till Katha. Let's be prepared. Yes, thank you. Now we shall finish the class today now. The rest of the portion in the next class we will discuss. I want to please go through this Kriyapadam, Dhatu and Kriyapadam and Langlakara of Upasarga. That you have to study. There is no big issue. Just if you go through this file is available in the drive because of nearly 170 something MB is there. I have not put the Nasti, Mahodaya. Just now I checked, Mahodaya. It is there or not? Printable notes. It is there, sir. It is there. Apashyat. Title, Mahodaya. There, sir. File title. Upasarga D. 21 Upasarga latest. 22 is there. 22. 23. 22, sir. 22. Printable notes. I am not able to find, Mahodaya. I am in the drive now. 21. Okay. Astu, Mahodaya. You can go through. You need not take the printout of all these things. Just to go through the drive itself. We can download and go through, Mahodaya. Correct. Because Astu, Mahodaya. File contains nearly 18 MB, and one more file is there. You need not take the printout because it is 62 MB is there. Same matter is repeating there only. So, that is 23 Upasarga. Another one. 22 and 23 you can go through by drive itself. Mahodaya. Dhanyawad, Mahodaya. In mobile it will take huge places also. Don't try it like that. First, we shall conclude the class at time out. The next class we will discuss further the same fight. Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Shubha Sayankalah Punam Milamaha. Punarmilamaha, Mahodaya. Dhanyawada, Mahodaya. पठत संस्कृतं वदत संस्कृतं पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे